श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र विद्यते युष्माकं पुरतः। प्रथमं श्लोकं गायामः। वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अस्य पदच्छेदः एवं भवेत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। जगद्गुरुम्। इदानीम् अन्वयं जानीमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं जगद्गुरुं देवं कृष्णं वन्दे अहं नमामि। इदानीम् अस्य श्लोकस्य सामान्यार्थं संस्कृतभाषया जानीमः। अत्र श्लोके कृष्णस्य प्रार्थना अस्ति, अहं कृष्णं नमामि वन्दे इति। कीदृशं कृष्णम् अहं वन्दे इति अत्र विद्यते। सः वसुदेवस्य पुत्रः सुतः अस्ति। वसुदेवसुतः, तं वसुदेवसुतं देवं पूज्यं, सः पूज्यः अस्ति, परमपूज्यः अस्ति। कंसचाणूरमर्दनं, कंसः च चाणूरः च कंसचाणूरौ तयोः मर्दनं, कंसचाणूरयोः मर्दनं कृत्वा सः दुष्टशिक्षणं कृतवान्, तादृशम् अहं नमामि। पुनश्च कीदृशः सः देवकी परमानन्दः, देवक्याः कृते, मातुः कृते सः अत्यन्तम् आनन्दं दत्तवान्। यदा पुत्रः अत्यन्तं श्रेष्ठं कार्यं करोति, सहजतया माता अत्यन्त प्रसन्ना भवति, सन्तुष्टा भवति। अतः श्रीकृष्णस्य माता अत्र देवकी कृष्णस्य कार्याणि, तस्य श्रेष्ठानि कार्याणि ज्ञात्वा अत्यन्त हर्षिता, आनन्दिता अभवत्। अतः देवक्याः परमानन्दकारिणं तादृशं कृष्णम् अहं वन्दे। पुनः कीदृशं? जगद्गुरुम् अहं वन्दे। सः जगतः गुरुः अस्ति। नाम यः आध्यात्मविद्यां पाठितवान् भगवद्गीता द्वारा, पुनश्च अर्जुनाय जीवनपथं दर्शितवान्, उपदिष्टवान्। अतः तादृशः एव भवति जगद्गुरुः। यः जीवस्य, परमात्मनः जगतः विषये पाठयति, बोधयति, यः आध्यात्ममार्गं दर्शयति, बोधयति, सः एव भवति जगद्गुरुः। तादृशं जगद्गुरुं कृष्णम् अहं नमामि वन्दे इति भावार्थः अत्र विद्यते। अयं श्लोकः अनुष्टुप् छन्दसि वर्तते। एकवारं गायाम। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। एतस्य श्लोकस्य पठनाभ्यासं कुर्वन्तु, कण्ठपाठं च कुर्वन्तु। शुभमस्तु। धन्यवादः।